ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुय्यमानोऽप्यगुणो विभुर्विजयते तराम्। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणं पठन्तः स्मः। स्वरप्रकरणेपि अत्र प्रत्ययस्वरप्रकरणम् अस्माकं क्रमे गतपाठे सम्पन्नम्। तत्र गतपाठे सूत्रद्वयं पठितं। थलि च सेटीडन्तो वा इति प्रथमं। सेटि थलन्ते पदे इडुदात्तः अन्तो वा आदिर्वा स्यात् इति अर्थः तत्र दृष्टः। नाम अत्र त्रैस्वर्यं भवति, त्रैस्वर्यं युगपन्न पर्यायेण भवति। अतः तत्र उक्तं यदा नैते त्रयः, नाम विकल्पे अभावपक्षे लिति इति प्रत्ययात् पूर्वम् उदात्तं स्यात्। लुलविथ नाम लुलविथ इत्यादयः प्रयोगः तत्र साधितः। अत्र चत्वारोऽपि प्रायेणोदात्ताः इत्युक्तम्। ततः उपोत्तमं रिति इति अन्तिमं सूत्रं पठितं। ऋत् प्रत्ययान्तस्य उपोत्तमम् उदात्तं स्यात् यदा हवनीये। नकारात् परतः विद्यमानः यः ईकारः सः अत्र उपोत्तमः भवति। अतः तस्य उदात्तता भवति। शेषनिघातः उदात्तादनुदात्तस्य स्वरितः इत्यादिकं सर्वं तत्र भवति। अयमन्तिमः षष्ठः पाठः प्रत्ययस्वरप्रकरणस्य अस्मत्क्रमे प्रवृत्तः अभूत्। मित्राणि, अधुना अस्माभिः अग्रिमप्रकरणम् आरभ्यते। स्वरसम्बद्धं, स्वरव्यवस्थासम्बद्धम् अग्रिमं प्रकरणं भवति। तत्र समासस्वरप्रकरणम्। समासस्वरप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे अधुना तत्र आरब्धः भवति। एतावता अस्माभिः धातुस्वराः, प्रातिपदिकस्वराः, प्रत्ययस्वराः, प्रातिपदिकस्वरे एव भिट् स्वराणामपि अन्तर्भावः कृतः, भिषोन्तोदात्तः इत्यधिकारमादाय। इदानीं समासस्वरविषये विशेषः पठ्यमानः वर्तते, पठिष्यते। यथा राजपुरुषः इति उदाहरणम् अस्ति। तत्र राज्ञः पुरुषः इत्यत्र, राज्ञः इत्यत्र षष्ठी वर्तते, पुरुषः इत्यत्र प्रथमा वर्तते। अतः क्रमशः षष्ठी प्रथमान्तयोः अनयोः समासः क्रियते। प्रकृते पूर्वपदस्य मूलप्रकृतिः राजन् इति भवति। राजन् इति शब्दः कनिन् प्रत्ययान्तः भवति। अतः नित्यादिर्नित्यम् इत्यनेन आद्युदात्तता तस्य भवति। एवं खलु पुरुष इति कुशन् प्रत्ययान्तः वर्तते, तस्यापि नित्यादिर्नित्यमित्यनेन आद्युदात्तता भवति। अतः उभयोः आद्युदात्तयोः शब्दयोः यदा समासः क्रियते तदा तत्र समासस्य इति एकं सूत्रं पठिष्यते। तेन सूत्रेण अन्त्यः यः षकारात् परतः विद्यमानः अकारः वर्तते तस्य उदात्तः भवति। ततः शेषनिघातेन सर्वेपि अनुदात्ताः भवन्ति इति एतादृशी काचित् विशिष्टा व्यवस्था प्रकृते पठनीया वर्तते। किञ्च समासप्रकरणे स्वरस्य विशिष्य अधिकं महत्त्वं वर्तते। यतः वयं जानीमः खलु समासे विविधाः विग्रहाः सम्पद्यन्ते।
लोकनाथः, उदाहरणाय लोकः नाथः यस्य सः लोकस्य नाथः, एवं खलु। तर्हि तत्र एतादृशी व्यवस्था अस्माभिः पठिष्यते। स्वरविशेषद्वारा अत्र तत्पुरुषो वा नाम अमुकप्रयोगे तत्पुरुषो वा बहुव्रीहिः वा इति अयं विवेकः कर्तुं शक्यः अथवा अयं निर्णयः कर्तुं शक्यः तेन। आम्, एषा तत्र प्रतिपत्तिः निश्चयः कश्चन जायते, आम् अत्र बहुव्रीहिः एव अथवा अत्र तत्पुरुषः एव इत्याद्येवम्। समीचीनम्। इतरे च विशेषाः एतादृशाः समासस्वरसम्बद्धाः अस्माभिः उत्तरोत्तरं पठिष्यन्ते एव। तत्र प्रकरणस्य आरम्भात् पूर्वं गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन् एकवारं, यथा परिपाठी नाम अस्मत् पाठे यथा आरम्भात् अस्माभिः अनुसृतम्, अतः तदपि पठित्वा अग्रे गच्छामः। किमुक्तं? सेट् इति किं? यथा पपाथ लित्स्वरः नन्विड्ग्रहणात् सेडेव थल् गृहीष्यते इति चेत् सत्यम्। इड्ग्रहणं तु यदेडागमः क्रियते तदा तस्य उदात्तार्थं स्यात्, तथा यथा कर्तुः क्यङ्सलोपश्च इत्यत्र सः। ततश्च यथा लुलविथ इत्यादौ चतुर्णां पर्यायेण उदात्तविधाने यैथेत्यादौ चतुर्थाभावेऽपि पर्यायेण उदात्तत्रयं भवति, एवम् इडभावेऽपि स्यादित्यर्थः। आहवनीय इति बाहुलकात् अधिकरणे नीयर् प्रीणनार्थात् कर्मणि वा ततो गतिसमासे कृदुत्तरपदप्रभृतिस्वरः इति एतावत्पर्यन्तः व्याख्याभागः च पठितः। अग्रे समासप्रकरणस्य आरम्भं कुर्वन् व्याख्याता मूले उक्तं तत्र सूत्रं यथावत् पठन्नस्ति। प्रथमं सूत्रम् अत्र समासस्वरप्रकरणस्य प्रथमस्य पाठस्य इत्थं भवति, नाम अस्मत्क्रमे प्रथमस्य पाठस्य इत्थं भवति समासस्य इति। षष्ठाध्यायः वर्तते, प्रथमः पादः वर्तते, 23-द्विशततमं च सूत्रम् इदं वर्तते। एवमेव अष्टाध्याय्यां तत्र समाससम्बद्धा व्यवस्था यद्यपि प्रकृते आधिक्येन सूत्राणि षष्ठाध्यायस्य एव पठिष्यन्ते, परन्तु षष्ठाध्याये अपि क्रमशः सर्वाणि उक्तानि इति नापि स्यात्, सूत्रक्रमे भेदः भवितुम् अर्हति। अस्तु। एवञ्च तत्र समासस्य इति सूत्रस्य पदच्छेदं यदि कुर्मः, पदच्छेदचिन्तनं यदि कुर्मः, तर्हि अत्र पदच्छेदस्य अवसरः एव नास्ति। कुतः? एकमेव पदं वर्तते, समासस्य षष्ठीविभक्तेः एकवचनान्तम् इदं भवति। इतः पूर्वम् अष्टाध्याय्यां यथा वयं जानीमः प्रसिद्धं सूत्रमस्माभिः श्रुतमेव, कर्षात् पदो घञोन्त उदात्तः तस्मात् उदात्तः अन्तः इति च पदम् अत्र लभ्यते, अनुवर्तते। समीचीनम्। अन्तोवत्याः इत्यपि सूत्रं सविधेव भवति, अतः अन्तग्रहणं तु तस्मादपि शक्यः गृहीतुम्। एवं तर्हि अर्थः कः? मूले अर्थः कृतः दृश्यते, अन्त उदात्तः स्यात् इति। नाम समासस्य एकवाक्यता कर्तव्या, शेषपूरणेन सूत्रार्थः कथितः वर्तते। समासस्य अन्तः उदात्तः भवति, नाम समस्तपदे अन्तिमः यः अचु, यतः वयं जानीमः उदात्तादयः धर्माः अचः एव सन्ति, अतः तत्र प्रकृते अचः स्थाने एव उदात्तविधानं भवति, अतः अन्त्यस्य स्थाने उदात्तता भवति, उदाह्रियते।
किं यज्ञश्रियम् इति। यज्ञस्य श्रीः तां यज्ञश्रियं व्याख्याता कथयति। षष्ठी तत्पुरुषः। श्रीशब्दस्य उदात्तत्वे कृते समासः जातः खलु। समासे श्री इत्यत्र विद्यमानः यः ईकारः तस्य उदात्तता भवति। आन्तरतम्याद् यङ् उदात्तः, आन्तरतम्यात् प्रकृते यः इयङ् भवति सः उदात्तः भवति इति। अतः नाम द्वितीयविभक्तेः एकवचने। अतः राजश्रियम् इत्यत्र तद् यकारात् परतः यः अकारः वर्तते, नाम प्रकृते राजश्रिय ततः अम् इति आयाति, तस्य च पूर्वरूपता भवति। अनुदात्तौ सुप्पितौ इत्यनेन अम् इत्येतस्य अनुदात्तत्वम् अस्ति एव। अतः इयङः इकारः अपि प्रकृते तदेव आन्तरतम्यात् उदात्तः एव भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन तत्र यकारात् परतः विद्यमानः यः अच वर्तते तस्य स्वरितविधानं भवति इति भावः। समीचीनम् इति तत्र समासस्य इति यत् सूत्रम् अस्माभिः अधुना पठितं खलु, षष्ठाध्यायस्य अन्तिमं सूत्रं भवति। क्षन्तव्यं, षष्ठाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रं भवति। इतः परं द्वितीयपादसम्बद्धानि सूत्राणि अस्माभिः अग्रे पठिष्यन्ते। समासस्य इति इत्यनेन यः स्वरः पठितः तस्य अपवादाः अग्रे प्रायशः पठिष्यन्ते। एषाञ्च अपवादानां सप्तदः विभागः अस्माभिः अवलोकयितुं शक्यते। यथा पूर्वपदप्रकृतिस्वरः, पूर्वपदाद्युदात्तस्वरः, पूर्वपदान्तोदात्तस्वरः, उत्तरपदप्रकृतिस्वरः, उत्तरपदाद्युदात्तस्वरः, उत्तरपदान्तोदात्तस्वरः, उभयपदप्रकृतिस्वरः इत्येवं रीत्या तद् क्रमशः अग्रे आगमिष्यति सर्वमपि। अपि च कथं नाम समासस्य इत्येतस्य अपवादाः कथं तत्र उपतिष्ठन्ते, कथं च लक्ष्यसिद्धिः क्रियते इत्येतस्मिन् विषये अपि विस्तरेण वयम् अग्रे पठिष्यामः। अधुना तावत् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति बहुव्रीहौ। षष्ठाध्यायस्य द्वितीयपादस्य प्रथमम् एव सूत्रमिदं भवति। इतः पूर्वं समासस्य इति गतपादस्य अन्तिमं सूत्रं भवति इति वयम् अष्टाध्यायीक्रममपि बुद्धौ स्थापयामः। तेन स्पष्टता काचित् भवति, अनुवृत्त्यादिषु चापि सौकर्यम् अनुभूयते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यस्ति। बहुव्रीहौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। ततः प्रकृत्या इति तृतीया विभक्तेः एकवचनान्तं भवति। पूर्वपदम् इति प्रथमा विभक्तेः एकवचनान्तं भवति। पूर्वञ्च एतत् पदञ्च पूर्वपदं कर्मधारयः भवति। ततः सूत्रार्थविचारः अस्माभिः कर्तव्यः अस्ति। मूले कथयति उदात्तस्वरितयोगी पूर्वपदं प्रकृत्या स्यात्। एवं खलु, नाम यत् पूर्वपदं समासे पूर्वपदं किञ्चन भवति, उत्तरपदं च किञ्चन भवति इति खलु वयं जानीमः। तत्र पूर्वपदम् उदात्तस्वरितयोगी नाम उदात्तस्वरेण युक्तः अथवा स्वरितस्वरेण युक्तः यदि भवति तर्हि तस्य पूर्वपदस्य प्रकृतिभावः भवति। अपि च अत्र प्रकृतिभावेन आशयः कः, सः विषयः अपि अत्रैव आदौ स्पष्टीकर्तव्यः। यथा सन्धिप्रकरणे प्रकृतिभावप्रकारः पठितः खलु, तन्नाम तत्र नाम
विकारं न प्राप्नोति वर्णः, क्वचित् सन्धिः न भवति। हरि एतौ प्रगृह्यत्वात् प्रकृतिभावः भवति, सन्धिकार्यं न भवति। प्रकृते तु नाम पूर्वपदे यदि कोऽपि उदात्तः स्वरितः वा अस्ति अथवा उदात्तस्वरितयोगिपूर्वपदं वर्तते, तत्र प्राप्तं स्वरपरिवर्तनं यत्किञ्चित् अपि तन्न भवति। यथा उदात्तः भवति अथवा स्वरितः भवति, तस्य विधानान्तरेण शेषनिघातः कथञ्चित् प्राप्तः यदि अनुदात्तं पदमेकवर्जम् इति, अथवा अन्यत् वा किमपि विधानं यदि प्राप्तं स्यात्, तन्न भवति पूर्वपदस्य स्वराः तथैव तिष्ठन्ति इति भावः। एवं खलु? तर्हि एतादृशीं व्यवस्थां दृष्ट्वा यः स्वरज्ञानमावहति सः निर्णयं कर्तुं शक्ष्यति, अस्मिन् पदे बहुव्रीहिसमासः वर्तते। पूर्वपदे विद्यमानस्वराः स्वरान्तरप्राप्तौ सत्यामपि परिवर्तनं न प्राप्तवन्तः, तथैव सन्ति, प्रकृत्या स्थिताः वर्तन्ते, अतः प्रकृते बहुव्रीहिः अस्ति। एवं खलु? एतदर्थं स्वरज्ञानम् अपेक्षितं भवति, यच्च अस्माभिः सूक्ष्मतया अग्रे पठिष्यते। समीचीनम्। इति सूत्रस्य अर्थः अस्माभिः विचारितः। इदानीं व्याख्याता सूत्रार्थविषये किं कथयन्नस्ति इति पश्यामः। कथयति, इह उदात्तस्वरितग्रहणम् अनुवर्तमानं, नाम गतसूत्रेभ्यः उदात्तविधानम् अनुदात्तविधानं स्वरितविधानं वा यद् अनुवर्तते तद्वति वर्तते। एवं खलु? नाम उदात्तः यस्मिन् वर्तते, पूर्वपदं प्रकृते कीदृशं, पूर्वपदेन अत्र किं ग्राह्यं नाम पूर्वपदे विद्यमान उदात्तः अथवा स्वरितः, नाम उदात्तयुक्तं पूर्वपदम् अथवा स्वरितयुक्तं पूर्वपदं तद्वति वर्तते। नाम उदात्तस्वरितयुक्तार्थे उदात्तस्वरितग्रहणं प्रकृते भवति। नाम तादृशं पूर्वपदं यद् उदात्तेन युक्तं स्वरितेन युक्तं वा भवति इति भावः। पूर्वपदं नाम एतेन सामान्यं पूर्वपदं न, तत् स्वरसहितं पूर्वपदम् इति भावः। अग्रे कथयति, पूर्वपदसामानाधिकरण्यात् सूत्रे प्रकृत्या इत्येतावदुक्ते अपि स्वरप्रकरणात् प्रकृतिस्वरेणैव प्रकृतिभावः विज्ञायते। पूर्वपदसामानाधिकरण्यात् सूत्रे तत्र बहुव्रीहौ प्रकृत्या पूर्वपदम् इति खलु सूत्रम् उक्तं। तत्र प्रकृत्या एतावदेव यदि कथ्यते, एतावद् उक्ते अपि स्वरप्रकरणात्, नाम स्वरप्रकरणप्रसङ्गः अयं वर्तते इति कृत्वा प्रकृतिस्वरेणैव प्रकृतिभावः ज्ञायते। नाम प्रकृतिस्वरः यः वर्तते, नाम सः तत्र स्वरः वस्तुतः स्वाभाव्येन यः वर्तते, पूर्वमेव यः स्वरः तत्र अस्ति, तेनैव प्रकृतिभावः भवति। नाम सः एव स्वरः, तत्र यः स्वरः अस्ति सः तथैव तिष्ठति, तस्य स्थाने अन्यः कश्चन स्वरः नायाति, स्वरपरिवर्तनं न भवति। तादृशः नाम सः तस्य स्वरस्य तादवस्थ्यं तथैव सः स्वरः तत्र तिष्ठति इति, स एव तत्र प्रकृतिभावः इति भवति, अपि च विज्ञायते इति। एतत् पूर्वपदम् इति ग्रहणात् लभ्यते इति कथयति व्याख्याता। पूर्वपदसामानाधिकरण्यात् लभ्यते इति कथयति व्याख्याता। अग्रे कथयति, पूर्वपदस्य प्रकृतिभावः तत्स्थयोः उदात्तस्वरितयोः प्रकृतिभावः प्रकृतिभावद्वारेण इत्याशयेन आह। नाम पूर्वपदस्य प्रकृतिभावः नाम कः अर्थः? तत्स्थयोः नाम पूर्वपदे विद्यमानयोः उदात्तस्वरितयोः प्रकृतिभावः भवति। नाम तत्र उदात्तः अस्ति अथवा स्वरितः अस्ति, सः उदात्तः तथैव उदात्तः एव तिष्ठति, सः स्वरितः तथैव स्वरितः एव तिष्ठति, तस्य स्थाने स्वरान्तरागमनं न भवति अथवा स्वरान्तरेण परिवर्तनं किञ्चन न भवति इति भावः।
इत्याशयणाः उदात्तस्वरितयोगीति इति आशयेनाः उदात्तस्वरितयोगीति। अतः मूले यद्यपि सामान्यतया सरलतया अस्माभिः सूत्रार्थः अवगतः एव, व्याख्यातुः विशिष्टभाषया अपि नाम एवम् अत्र सूत्रार्थः लब्धः भवति इति अयं विचारः अत्र कृतः। समीचीनम्। ततः अग्रे अधुना उदाहरणं प्रदत्तं वर्तते, तत् पश्यामः। चित्रेति मूले सत्यश्चित्रश्रवस्तमः इत्यस्ति। चित्रश्रवस्तमः इत्यत्र स्वरविचारः कर्तव्यः। व्याख्याता कथयति श्रूयते इति श्रवः नाम विग्रहादिकं सर्वं प्रदर्शयन्नस्ति अस्य पदस्य। श्रूयते इति श्रवः कोऽर्थः तस्य कीर्तिः। चित्रं श्रवः यस्य सः चित्रश्रवाः। श्रवः इति असुन् प्रत्ययान्तः शब्दः। नाम चित्रम् अर्थात् विचित्रं नाम आश्चर्यमयं। श्रवः अर्थात् कीर्तिः वर्तते यस्य सः चित्रश्रवाः भवति। एवं खलु? समीचीनं। चित्रश्रवसशब्दस्य विभक्तिकार्यादिकं कृत्वा प्रथमाविभक्तेः एकवचने इदं रूपं लभ्यते। चित्रश्रवस् इति मूलशब्दः। कथयति ततस्तमप्। एवं खलु? अतिशायने तमभिष्ठनौ। चित्रशब्दः ततस्तमप् चित्रशब्दः भिट्स्वरेण अन्तोदात्तः। एवं खलु? भिषोन्त उदात्तः कः चित्रशब्दः। अतः चित्रशब्दस्य तत्र अन्त्यः यः अकारः अस्ति तस्य अन्तोदात्तता वर्तते। ततः परस्य उदात्तादनुदात्तस्य स्वरितः। व्याख्यातुः ततः परस्य उदात्तादनुदात्तस्य इति स्वरितः इति यदुक्तं खलु, ततः अपि पूर्वं प्रकृते नाम चित्रश्रवस् इत्यवस्थायां तत्र उक्तं खलु चित्रशब्दः फिट्स्वरेण अन्तोदात्ततां भजते। इदानीं यदि अत्र समासस्य इत्यनेन समासस्य अन्तोदात्तः क्रियेत तर्हि ततः शेषनिघातनम् अनुदात्तं पदमेकवर्जम् इत्यनेन सर्वत्रापि शेषनिघातनम् अनुदात्तस्वरः स्यात्। एवं न वा? चित्रशब्दे अपि विद्यमानम् अचद्वयं यदस्ति तयोः अपि अनुदात्तत्वं स्यात्। अतः तन्मा भूत् इति कृत्वा बहुरीहौ प्रकृत्या पूर्वपदम् इत्यनेन सूत्रेण प्रकृते पूर्वपदे यः वर्तते अन्त्यः उदात्तः फिट्स्वरेण अन्तोदात्तः इति यदुक्तं तस्य प्रकृतिभावः भवति। सः तथैव तिष्ठति। सम्यक्। तदनन्तरं तम् उदात्तम् आदाय समग्रस्य पदस्य शेषनिघातः भवति। सम्यक्। तत्र ततः कथयति। इदानीं पश्यन्तु, चित्रश्रव इत्यत्र चित्र नाम समासे अत्र इत्यत्र विद्यमानः यः अकारः वर्तते सः अकारः उदात्तः भवति। ततः शेषनिघातः जायते। नाम अन्ये सर्वेपि स्वराः अनुदात्ताः सम्पद्यन्ते। ततश्च तत्र व्याख्यातुः पङ्क्तेः समन्वयनं कर्तव्यं। किं? ततः परस्य उदात्तादनुदात्तस्य इति स्वरः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितः स्वरः इति न स्वरितः भवति। अतः श्र इत्यत्र विद्यमानः यः अकारः भवन्तः मूले अपि द्रष्टुं शक्नुवन्ति, सः स्वरितः वर्तते। ततः परस्य स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयः नाम एकश्रुतिः अत्र जायते। एकश्रुतेः विषये च वयं श्रुतवन्तः स्मः। त्रैस्वर्यं न भवति तत्र। समानः एव कश्चन नाम त्रैस्वर्यभिन्नः स्वरः तत्र भवति।
त्रिस्वरभिन्नः स्वरः समानः एव तत्र भवति, सः न उदात्तः कथयितुं शक्यते, न च अनुदात्तः, न च स्वरितः कथयितुं शक्यते इति भावः। समीचीनम् इति। ततः इदानीं दलकृत्यानि पश्यामः। बहुव्रीहौ एषा व्यवस्था अग्रेपि द्रष्टव्या। तर्हि सत्यचित्रश्रवस्तमः इत्यत्र चित्र इति उदात्तः वर्तते, अन्ये सर्वेपि अनुदात्ताः जाताः। तदनन्तरं उदात्तादनुदात्तस्य स्वरितः इत्यनेन उदात्तात् परतः अयं स्वरितः जातः वर्तते इति कृत्वा, अपि च प्रकृते अन्तोदात्तता नाम समासस्य अन्ततोदात्तता न जाता, अन्यथा शेषनिघातः भवति स्म। अतः प्रकृते तत्र प्रकृतिभावः वर्तते। अतः एतेन प्रकृतिभावेन ज्ञायते प्रकृते बहुव्रीहिसमासः वर्तते। बहुव्रीहिसमासगता एषा व्यवस्था वर्तते इति भावः। चित्रं शवः यस्य सः चित्रश्रवाः। अतः अत्र वयं क्षन्तव्यं सत्यचित्रश्रवः। अतः अत्र वयं सत्यचित्रञ्च एतत् श्रवः च इत्येवं विग्रहं न कर्तुं शक्नुमः। स्वरव्यवस्थया अत्र निर्णयः भवति। सम्यक्। अग्रे इदानीं दलकृत्यम् उपस्थाप्यते। किं तदिति चेत् उदात्तेत्यादि किम् तदिदं कुतः उच्यते इति सूत्रार्थे। उदात्तस्वरितयोगिपूर्वपदं प्रकृत्या स्यात्। तत्र कथयति सर्वानुदात्ते पूर्वपदे समासान्तोदात्तत्वमेव। एवं खलु। यदि पूर्वपदं सर्वानुदात्तभूतं वर्तते, तत्र उदात्तः कोऽपि नास्ति, स्वरितो वा कोऽपि नास्ति, तर्हि तु समासान्तोदात्तत्वमेव इति। तर्हि तु समासस्य इत्यनेन अन्तोदात्तता भवत्येव इति भावः। तद्यथा तत्र प्रत्युदाह्रियते, नाम समपादः इत्यस्ति। समौ पादौ यस्य सः समपादः। व्याख्याता कथयति त्वत्वसमसिमेत्यनूच्चानि, पूर्वं फिटसूत्रमागतं खलु, इति सर्वानुदात्तः समशब्दः। एवं खलु। फिटसूत्रे एषा व्यवस्था पठिता, अतः अत्र अहं चिन्तयामि भ्रमः न स्यात्। समशब्दः सर्वानुदात्तः। पादशब्दो वृषादीनाञ्च इति आद्युदात्तः। सम्यक्। अत्र समासान्तोदात्तत्वमेव, नाम बहुव्रीहिः अस्ति चेदपि समासान्तोदात्तत्वमेव भवति। केन? समासस्य इत्यनेन सूत्रेण। ततः प्रकृते तत्र शेषनिघातः, अनुदात्तं पदमेकवर्जम् इति भवति। अतः मूले द्रष्टुं शक्नुमः समपाद इत्यत्र दकारात् परतः विद्यमानः अन्त्यः अकारः एव उदात्तः, अन्यत् सर्वे स्वराः तत्र अनुदात्ताः वर्तन्ते इति अत्र अस्ति विशेषः। समीचीनम्। एतद् अत्र नाम अत्रापि बहुव्रीहिः अस्ति इति फिटसूत्रव्यवस्थाम् अपि यः जानाति, समशब्दः सर्वानुदात्तः भवति इति यः जानाति, नाम तर्हि अन्तोदात्तता अस्ति चेदपि प्रकृते बहुव्रीहिः एव वर्तते, नाम पूर्वपदप्रकृतिस्वरः अत्र न जातः इति तदेव स्वरज्ञानवान् एव एतादृशं निर्णयं कर्तुं शक्नोति खलु इति महत्त्वम् एतेषां स्वराणाम् अथवा अस्याः स्वरव्यवस्थायाः वर्तते। वैदिकानां लौकिकानां च समासपदानाम् अर्थनिर्णयाय। एवं खलु। इति एतावान् विशेषः बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रे भवति। अत्र पूर्वपदप्रकृतिस्वरविधानं च अस्माभिः दृष्टम्। इदानीम् अग्रिमं सूत्रं पश्यामः। व्याख्याता तत्र अग्रिमसूत्रं प्रति इङ्गितं करोति। कथयति
तुल्यश्वेत इति। तत्तु उदाहरणम् अस्ति, न तु सूत्रं प्रति कथयन् अस्ति। अतः सूत्रमपि पश्यामः। सूत्रमादौ पठामः। सूत्रं भवति तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः। पुनः पठामि। तत्पुरुषे तुल्यार्थ क्षन्तव्यं तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इति भवति सूत्रम्। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र तत्पुरुषे सप्तमीविभक्तेः एकवचनान्तमिदं पदं भवति। तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। समीचीनं। विग्रहः द्रष्टव्यः। तुल्यार्थश्च तुल्यः अर्थः यस्य सः तुल्यार्थः। तत्र तुल्यार्थश्च तृतीया च सप्तमी च उपमानञ्च अव्ययञ्च द्वितीया च कृत्याश्च। तुल्यार्थ तृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इत्येवम् इतरेतरयोगद्वन्द्वः प्रकृते भवति। प्रथमान्तम् इति तु उक्तमेव। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। ततः सूत्रस्य अर्थः द्रष्टव्यः। मूले कथयति पश्यन्तु। सप्तैते पूर्वपदभूताः तत्पुरुषे प्रकृत्या स्युः इति शेषः। तत्पुरुषसमासे तुल्यार्थाः ये शब्दाः वर्तन्ते, नाम तुल्य इत्येतस्मिन् अर्थे प्रयुज्यन्ते ये शब्दाः, तृतीया इत्यनेन तदन्तविधिना तृतीयान्ताः शब्दाः अथवा तृतीयान्तानि पदानि ग्राह्याणि, सप्तम्यन्तानि पदानि ग्राह्याणि, उपमानवाचकशब्दाः ये वर्तन्ते सर्वेपि तत्पुरुषे ते आगताः। अव्ययं किञ्चन पूर्वपदत्वेन वर्तते, द्वितीयान्तं किञ्चन पूर्वपदत्वेन वर्तते, अथवा कृत्यप्रत्ययान्तं किञ्चन पूर्वपदत्वेन यदि अस्ति तर्हि तत्रापि प्रकृतिभावः भवति इति। पूर्वपदप्रकृतिस्वरविधायकमेव इदमपि सूत्रं तत्र भवति। समीचीनम्। इदानीं क्रमशः नाम सूत्रस्य अर्थः ज्ञातः। क्रमशः इदानीं तत्र वयम् उदाहरणानि पश्यामः। सप्तविषयाः प्रकृते वर्तन्ते। एकैकं विषयम् आदाय चिन्तनं कुर्मः। सम्यक्। तत्र तुल्यश्वेत इति। तर्हि कः अस्ति प्रथमः विषयः? तुल्यार्थवाचकः शब्दः कश्चन यदि पूर्वं भवति, अथवा तुल्यशब्दोऽपि भवितुम् अर्हति। तुल्यश्वेतः कथयति नौवयो धर्मविषमूलमूल इति यति, नाम यत् प्रत्ययः भवति क्व तुल्य इति शब्दे। यतो नावः यत् प्रत्ययान्ततायाता किल आद्युदात्तः तुल्यशब्दः। तर्हि प्रकृते तुल्यश्वेतः इत्यत्र तुल्यश्चासौ श्वेतश्च तत्पुरुषः अस्ति। अत्र सर्वेषु उदाहरणेषु तत्पुरुषः एव इत्यपि अस्माभिः न विस्मर्तव्यं। सम्यक्। तर्हि आद्युदात्तस्तुल्यशब्दः नाम तुल्यशब्दः यः वर्तते सः आद्युदात्तः भवति। सदृक्श्वेतः सदृशश्वेतः इति नाम एवम् अर्थः अत्र गृहीतुं शक्यते, अथवा इमानि अपि उदाहरणानि अत्र भवितुमर्हन्ति। यथा सदृक् इति तुल्यार्थः शब्दः, सदृश इत्यपि तुल्यार्थः शब्दः वर्तते। परन्तु सदृक् इत्येतद् उदाहरणं मूले न दृश्यते खलु। अस्तु पश्यामः, एकवारं व्याख्यातारं पठित्वा आगच्छामः। समानान्ययोश्च इति क्विन्नन्तस्य सदृक्शब्दः गतिकारकोपदातकृत् इति कृदुत्तरपदप्रकृतिस्वरेण अन्तोदात्तः।
एवं सदृशब्दः कञ्यन्तो मध्योदात्तः। परन्तु सदृशब्दविषये मूले विचारः तत्र न कृतः दृश्यते। अस्तु, व्याख्यातुः सविधे कदाचित् तादृशः पाठः स्यात्, अथवा अतिरिक्तं तुल्यार्थपूर्वपदमादाय विचारं कुर्वन् स्यात् व्याख्याता इत्यपि भवितुम् अर्हति। समीचीनं। ततः तुल्यश्वेतः इत्यत्र विचारं कुर्मः। तुल्य इति शब्दः आद्युदात्तः वर्तते इत्युक्तं खलु। अतः शेषनिघातेन तत्र तुल्य इति शब्दे एव ल्य इत्यत्र यः अकारः वर्तते तस्य अनुदात्तता भवति। अपि च व्याख्याता तत्र मूले कथयति कृत्यतुल्याख्या अजात्या इति तत्पुरुषः। इदञ्च सूत्रमस्माभिः पूर्वं समासप्रकरणे पठितं। कृत्यप्रत्ययान्तानां तुल्यपर्यायाश्च सुबन्ताः अजातिवचनेन समस्यन्ते। कृत्यप्रत्ययान्ताः तुल्यपर्यायाश्च ये सुबन्ताः अजातिवचनेन समस्यन्ते। तर्हि प्रकृते श्वेतशब्दः यः अस्ति सः अजातिः, अजातिवाचकः अस्ति एव, नाम जातिवाचकः नास्ति, गुणवाचकः वर्तते इति तत्पुरुषः इत्यनेन सूत्रेण तत्पुरुषसमासः भवति इति भावः। तर्हि प्रकृते तदेव समासस्य इत्यनेन अन्तोदात्तता यदि स्यात् तर्हि तु तस्य शिष्टस्वरत्वेन परिगणनं कृत्वा अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः स्यात्, अनिष्टाः स्वराः प्रसृताः स्युः न वा? परन्तु तन्न भवति। अत्र तदेव तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इत्यनेन प्रकृतिभावः भवति। अतः तुल्यशब्दः यः आद्युदात्तः वर्तते सः तथैव तिष्ठति, अपि च शेषनिघातत्वेन तत्र यः अन्ते अनुदात्तः वर्तते सोऽपि लभ्यते इति भावः। अपि च समस्तशब्दस्यापि अत्र शेषनिघातः भवत्येव। अतः उदात्तादनुदात्तस्य स्वरितः इत्यनेन ल्य, नाम तु इत्यत्र उकारः उदात्तः खलु, ततः ल्य इत्यस्य यः अकारः वर्तते सः स्वरितः भवति। अपि च श्वेतः इत्यत्र स्वरितासंहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः तथैव अवगन्तव्या, यथा गत उदाहरणे, नाम गतसूत्रस्य उदाहरणे व्याख्याता उक्तं ततः परस्य स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः जायते इति। समीचीनं। तर्हि तत्र तुल्यार्थपूर्वपदत्वेन यः तत्पुरुषः भवति, अथवा तुल्यार्थपूर्वपदे सति यः तत्पुरुषः भवति, तत्र पूर्वपदप्रकृतिस्वरविधानम् एतेन सूत्रेण यद्भवति तस्य इदं प्रथमम् उदाहरणम् अस्माभिः दृष्टम्। समीचीनम्। अधुना द्वितीयः विषयः सूत्रे यः अस्ति तमादाय चर्चा अस्माभिः क्रियते। नाम उदाहरणं दृश्यते। किमुक्तं? तृतीया इत्युक्तं, नाम पूर्वपदं तृतीयान्तं स्यात् तत्पुरुषे इति भावः। आं, तर्हि इतोपि नाम तुल्यश्वेतः इति उदाहरणं साधितं खलु, तर्हि तत्र स्वरविवेकेन इदं ज्ञातुं शक्यते अत्र तत्पुरुषः वर्तते इति। तुल्यश्चासौ श्वेतश्च इत्येवं रीत्या। किरिणेति व्याख्याता अग्रिम उदाहरणं प्रति इङ्गितं करोति। कीरिकाणः, सम्यक् कथयति, कृ गृ शृ कुठिमिदि छिदिभ्यश्च इत्यौणादिकः इः सः च कित् क्व किरि इति शब्दविषये कथयन् अस्ति। भुजेः किच्च इत्यतः किदित्यनुवर्तमानात् तेन किरिगिरिशब्दौ प्रत्ययस्वरेण अन्तोदात्तौ इति। एवं खलु? नाम तत्र कितः इति भवति खलु सूत्रं, तेन अन्तोदात्तता अत्र भवति इति भावः। तच्च अस्माभिः पूर्वं पठितम्। तर्हि अन्तोदात्तता वर्तते किरि इति शब्दस्य
समासः वर्तते तत्र विग्रहः नाम किरीणाकाणः तृतीया तत्कृतार्थेन गुणवचनेन इत्यनेन खलु समासः भवति। अतः समासस्य इत्यनेन अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीयाकृत्याः इत्यनेन तत्र पूर्वपदस्वरः यः उदात्तः वर्तते तस्य प्रकृतिभावः भवति, सः तथैव तिष्ठति। अतः तमेकं शिष्टस्वरं प्रकृते पुरस्कृत्य शेषनिघातः भवति। ततः नाम किरि इत्यत्र अन्तोदात्तता भवति खलु, शेषनिघातः भवति। कि इत्यस्य इकारः यः अस्ति सः अपि तत्र अनुदात्तः भवति, परन्तु उदात्तादनुदात्तस्य स्वरः इत्यनेन का नाम किरिकाणः का इत्यत्र विद्यमानः यः आकारः सः स्वरितः भवति। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन च प्रचयः अर्थात् एकश्रुतिः च अत्र अवगन्तव्या भवति। सम्यक् इत्यस्ति। तृतीयः विषयः भवति सूत्रे तत्र तादृशः तत्पुरुषः यत्र सप्तम्यन्तम् उपमानवाचकं भवति। तत्सम्बद्धम् उदाहरणम् अग्रे उदाह्रियते। प्रकृते नाम उदाहरणं दत्तमस्ति खलु, व्याख्याता इङ्गितं करोति मन्दयत् सखम् इति। तत्र मूले पश्यामः पतयन् मन्दयत् सखम्। मन्दयत् सखम् इति साधनीयं। तत्र विग्रहं कथयन् अस्ति। आदौ सामान्यतया उदाहरणचर्चां कृत्वा पुनः व्याख्यानं प्रति आगच्छामः। मन्दयति मादके इन्द्रे नाम मन्दयति अर्थात् मादके इति तस्य अर्थः कृतः अस्ति। इन्द्रे यदनन्तरं पूर्णविरामः अस्ति, सः तत्र अनपेक्षितः। यदि भवतां पुस्तके नास्ति तर्हि वरम्, अन्यथा तत् अपसारयन्तु। मन्दयति अर्थात् मादके नाम पङ्क्तिः एव अवगन्तव्या। मन्दयति अर्थात् मादके इन्द्रे सखेति सप्तमी तत्पुरुषः नाम मन्दयति सखा मन्दयत् सखा। मन्दयति इति मन्दयत् इति शब्दस्य शत्रन्तस्य सप्तमी विभक्तेः एकवचने भवति। पतयन् मन्दयत् सखं तर्हि प्रकृते मन्दयत् सखम् इत्यत्र मन्दयत् इति यद् वर्तते तद् सप्तम्युपमानवाचकत्वम् अत्र भजते। तत् प्रसङ्गानुरोधेन ज्ञातव्यं यत्रत्यः अयं प्रयोगः स्वीकृतः वर्तते। अतः प्रकृते मन्दयति सखं मन्दयति सखा मन्दयति सखा इति सप्तमी तत्पुरुषः भवति। मन्दयत् सखि समासान्तः टच् प्रत्ययः भवति, अलोपादिकं कृत्वा मन्दयत् सख इति शब्दः अत्र जायते। सम्यक्। एवं सामान्यतया मया अत्र उभयोः शब्दयोः मन्दयत् इत्येतस्य सख इति च कथं लब्धम् एतस्य सामान्यतया चर्चा कृता वर्तते। स्वरचर्चा तु अत्र कर्तव्या वर्तते। नाम मन्दयत् इति शब्दः कीदृशः भवति, तत्र समासस्य इत्यस्य प्राप्त्या किम् अनिष्टं भवति इति सर्वम् अत्र द्रष्टव्यमस्ति। व्याख्याता कथयति पश्यन्तु। मदि स्तुत्यादिषु ण्यन्ताल् लटः शत्रादेशः नाम इति सः अतः तत्र नुमपि भवति। ण्यन्तात् धातोः लट् भवति, ततः शत्रादेशः मन्दयत् इति भवति। तस्य छन्दस्युभयथा इति आर्धधातुकत्वेन शबभावात् नाम शप् अत्र न भवति, तस्य कस्य शत्रादेशः इत्येतस्य आर्धधातुकत्वेन शबभावात् तास्यनुदात्म्यं गितुपदेशाल्लसार्वधातु पुनः क्षन्तव्यः पुनः वदामि। तास्यनुदात्म्यं गितुपदेशाल्लसार्वधातुकमनुदात्तमह्निमोः इति निघातो न। सम्यक्। नाम आर्धधातुकत्वं भवति, अतः तेन निघातः नाम अनुदात्तत्वं न भवति। अस्माभिः गतपाठेषु एव तस्य सम्यक्तया पठनं कृतम्, अतः अस्याः पङ्क्तेः अवगमने मन्ये क्लेशः न स्यात्।
कथयति अतः प्रत्ययाद्युदात्तत्वमेव इति। एवं खलु कस्य शतुः इत्यर्थः एवं खलु। अतः मन्दयत् इत्यत्र अत् इत्यत्र यः अकारः सः नाम अत् इति प्रत्ययः खलु अतः शतुः प्रकृते आद्युदात्तत्वमेव भवति इति भावः। सम्यक्। अग्रे कथयति णेरणिण्टि इति णिलोपस्तु न तं प्रति सार्वधातुकत्वाश्रयणात् न च वैपरीत्यमाश्रयणीयम् छन्दसि दृष्टानुविधानात् इत्थं मन्दयत् शब्दोऽन्तोदात्तः मन्दयत् शब्दः यः वर्तते सः अन्तोदात्तः वर्तते। सम्यक्। तर्हि समासस्य इति अन्तोदात्तता प्रकृतेन भवति परन्तु अस्य यः अत्र स्वरः वर्तते अस्य प्रकृतिभावः भवति अयं तथैव तिष्ठति इति कृत्वा शेषनिघातः भवति। सम्यक्। नाम तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमानाव्ययद्वितीया कृत्याः इत्यनेन प्रकृतिभावः जातः शेषनिघातः। तदनन्तरं मन्द इत्येतस्य मन्दयत् इत्यत्र वर्जम् अन्यत् स्वरद्वयम् अनुदात्तत्वं भजते। ततः मन्दयत् सखम् इति अस्ति खलु मन्दयत् सखम् आम् सकारस्य यः अकारः वर्तते तस्य तत्र अनुदात्तता भवति उदात्तादनुदात्तस्य स्वरितः। ततः नाम खकारस्य यः अकारः तस्य स्वरितात् संहितायाम् अनुदात्तः इत्यनेन प्रचयः भवति इति भावः। सम्यक्। इति एषा अत्र काचित् विशिष्टा व्यवस्था वर्तते इति द्वितीये अस्मिन् उदाहरणे अत्र भवति विशेषः। इदानीम् अग्रे तृतीयः नाम तुल्यार्थविषय उदाहरणं दृष्टं तृतीयान्तपूर्वपदस्य नाम तुल्यार्थपूर्वपदस्य उदाहरणं दृष्टं तृतीयान्तपूर्वपदस्य उदाहरणं दृष्टं सप्तम्युपमानपूर्वपदस्य उदाहरणं दृष्टम् अधुना अग्रे क्षन्तव्यः सप्तम्यन्तपूर्वपदस्य उदाहरणं दृष्टम्। अतः गत उदाहरणे तत्किञ्चित् परिष्कुर्वन्तु तद्मया प्रमादादुक्तम् उपमानवाचकत्वस्य तद्विषयद्वयं भिन्नम् अस्ति एवं खलु। सप्तम्यन्तपूर्वपदस्य विषयः भिन्नः उपमानपूर्वपदस्य विषयः भिन्नः। उपमानपूर्वपदस्य विषयः अयं भवति कः शस्त्री श्यामा इति। समीचीनं। तर्हि अत्र कथं विग्रहः इति चेत् शस्त्री श्यामा इव एवं खलु। अत्र व्याख्यात्रा या कापि चर्चा न कृता वर्तते। तत्र गौरादिगणे अयं शब्दः शस्त्री इति पठ्यते नीषन्तः वर्तते अन्तोदात्तता च अस्य वर्तते प्रत्ययः खलु। अतः तस्य उदात्तता प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ सुप् नास्ति पिदपि नास्ति। अतः अन्तोदात्तता अस्य भवति अथवा फिट् स्वरेण फिषोन्त उदात्तः इत्यनेनापि अन्तोदात्तता लभ्यते खलु। शस्त्री श्यामा इव इति विग्रहे प्रकृते उपमानानि सामान्यवचनैः अपि च गत उदाहरणं यदा आसीत् तत्र मन्दयति सखा इत्यत्र तदेव सप्तमीशौण्डैः इति योगविभागादिभिः समासः द्रष्टव्यः अथवा एवं सप्तमीसमासः वक्तव्यश्चेत् योगविभागः कर्तव्यः एव न वा। अन्यथा सप्तमी सत्यं केवलसमासः अपि वक्तुं शक्यते यतः प्रकृतसूत्रेण तु पूर्वपदं तत्र सप्तम्यन्तम् अपेक्षितम् इत्येव अपेक्षा न वा। परन्तु केवलसमासकोटौ तत्पुरुषत्वं न स्यात् खलु इत्यपि अस्ति किल। अतः एकः विचारः तत्र क्षन्तव्यः। अग्रिम उदाहरणचर्चातः पूर्वम् एकः विचारः अत्र अन्यः कर्तुम् इष्यते मया। शौण्डादिगणः अस्ति खलु तत्र
शौण्डधूर्तकितबव्याडप्रवीण संवित अन्तर अधिपटुपण्डितकुशलचपलनिपुण एवं सखा शब्दः नास्ति, अतः एतेन ज्ञायते योगविभागेन तत्र समासः कर्तव्यः। नाम एतत् उदाहरणं दृष्ट्वा ज्ञायते। भाष्येपि यदि इदम् उदाहरणम् अस्ति, सूत्रम् इदं यदि वा तत्र व्याख्यातं, तर्हि तत्र नाम योगविभागाय प्राबल्यं लभ्यते। नाम सप्तमी इति योगविभागः भाष्ये न दृश्यते इति खलु उच्यते। परन्तु तत्र एवं रीत्या क्वचिद् युक्त्या योगविभाग विषयः प्रतिपादयितुं द्रष्टुं वा शक्यः। अस्तु, भवतु। नाम तर्हि शस्त्रीश्यामा इव उपमानानि सामान्यवचनैः इत्यनेन सूत्रेण प्रकृते समासः भवति। समासस्य इत्यनेन अन्तोदात्तत्वकारणात् शेषनिघातः प्राप्तः आसीत्, परन्तु तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमानाव्यये द्वितीया कृत्याः इत्यनेन सूत्रेण प्रकृतिभावः भवति। नाम पूर्वपदे अन्तः उदात्तः यः वर्तते स्वरः सः तथैव तिष्ठति, तत्स्थाने परिवर्तनं यत्किमपि नायाति। अतः तत्र नाम शेषनिघातः भवति। ततः शस्त्रीश्याम नाम उदाहरणं शस्त्रीश्याम इत्यस्ति खलु, तत्र श्या इत्यत्र यः आकारः वर्तते तदेव उदात्तादनुदात्तस्य स्वरितः भवति। मा इत्यत्र तस्य प्रचयः भवति, नाम एकश्रुतिः भवति स्वरितासंहितायाम् अनुदात्तानाम् इति। अपि च तत्र शकारात् नाम प्रथमः अकारः, नाम प्रथमः शवर्णः यः अस्ति ततः परतः यः अकारः वर्तते तस्य च अनुदात्तत्वं शेषनिघातेन लभ्यते एव। समीचीनम्। इति उपमानपूर्वपदस्य तत्पुरुषस्य तत्र प्रकृतिभावः, नाम पूर्वपदप्रकृतिस्वरत्वस्य इदम् अत्र उदाहरणं दृष्टम्। सम्यक्। अग्रे सूत्रे वर्तते अव्यय, नाम तत्र तत्पुरुषे पूर्वपदं यदि अव्ययं भवति तदा तत्रैकं वार्तिकं पठ्यमानं वर्तते। तद्वार्तिकं पठामः। व्याख्याता इङ्गितं करोति, अव्यये इति कथयति। तत्र अव्यये नैकुनिपातानाम् इति वार्तिकम्। वार्तिकस्य अर्थः आदौ द्रष्टव्यः। नाम तत्र व्याख्यात्रा यद्यपि अत्र विशिष्टाः विचाराः क्रियमाणाः वर्तन्ते, परन्तु वयम् अर्थं सामान्यतया पश्यामः। नाम अव्ययग्रहणं कृतं खलु सूत्रे, तेन प्रकृते सर्वाणि अपि अव्ययानि ग्राह्याणि इति नास्ति, परन्तु नै इत्याख्यम् अव्ययं, कु इति अव्ययं, निपातसंज्ञकानि च यानि अव्ययानि, एवं खलु, तान्यव अव्ययानि प्रकृते ग्राह्याणि नेतराणि इति भावः। सम्यक्। इति तत्र अर्थः। उदाहरणम् अग्रे चर्चयिष्यते। अयज्ञो वा एषः। अस्तु, व्याख्यागतं विशेषमपि पश्चात् पश्यामः। आदौ उदाहरणमेव साधयामः। न यज्ञः अयज्ञः, न लोपो न इत्यनेन नकारस्य लोपः भवति खलु। न इति समासः अस्ति अत्र तत्पुरुषसमासः, अयज्ञ इति जायते। निपाताः तु आद्युदात्ताः भवन्ति। निपाताः आद्युदात्ताः इति पूर्वं पठितं खलु। अतः नकारात् अकारः यः वर्तते सः आद्युदात्तः वर्तते। समासस्य इत्यनेन अन्तोदात्तत्वकारणात् शेषनिघातः प्राप्तः, परन्तु प्रकृतसूत्रेण तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमानाव्ययद्वितीया कृत्याः इत्यनेन तत्र प्रकृतिभावः एव भवति। ततः शेषनिघातः भवति। नकारात् अकारः यः सः उदात्तः एव भवति।
अन्ये अनुदात्ताः भवन्ति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन यकारात् परतः विद्यमानः अकारः उदात्तः भवति। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः नाम प्रचयः भवति। ज्ञ इत्यत्र विद्यमानः अकारः प्रकृतिभावत्वं प्राप्नोति इति भावः। समीचीनम्। इदानीम् अत्र विशेषः अस्ति, व्याख्याता द्रष्टव्यः। किं कथयति इदन्नाम, निपातत्वादेव सिद्धे नैग्रहणम्, एवं खलु पूर्वपक्षः अयं भवति। नै अपि निपातत्वं भजते खलु, तस्य निपातत्वमस्ति एव, अतः किमर्थम् अत्र नैग्रहणं कर्तव्यं न वा? तर्हि कुनिपातानाम्, अव्यये कुनिपातानाम् इत्येव खलु वक्तव्यम् इति चेत् तथापि न, निपातत्वेनैव नयः अपि ग्रहणेन नैग्रहणं पुनरपि प्रकृते कृतं वर्तते इति चेत् सिद्धे सति आरभ्यमाणः विधिः अथवा अतिरिक्तं वचनं किमपि ज्ञापयति इति ऋषीणां वचस्सु अथवा वचनेषु सः व्यवहारः अस्माभिः सुपरिचितः, अस्माकं सुपरिचितः एव अस्ति। किं कथयति पुनः पश्यन्तु, निपातत्वादेव सिद्धे नैग्रहणम् नैग्रहणम् अकरणिरित्यादिः, अकरणि इति प्रयोगः, अकरणिरित्यादौ परस्यापि कृत्स्वरस्य बाधनार्थम् अकरणिरित्यादौ आक्रोशे नञ्यनिः इत्यनिः अनि प्रत्ययः। किञ्च तिस्रः इत्यत्र तिसृभ्यो जसः इति सतिशिष्टोऽपि विभक्तिस्वरः नञ्स्वरेण बाध्यते। अपि च चत्वारः अनड्वाहः इत्यत्र सतिशिष्टोऽप्यां स्वरो बाध्यते। अव्यय इत्यत्र जीदृक्षि इत्यादिना धातुना समासं निपात्य इनिः क्रियते। तस्यापि स्वरस्य बाधनार्थं कुग्रहणं चादिषु पाठाभावात्। कुग्रहणस्य प्रयोजनमपि उक्तवान् अस्ति। एतद् अग्रे विचाराः किञ्चित् भिन्नाः आरब्धाः वा इति। तत्र किमुक्तं नाम आद्यां पङ्क्तिं यदि पठामः, अकरणिः इत्यादौ परस्यापि कृत्स्वरस्य बाधनार्थं, कृत्स्वरः अग्रे आगमिष्यति, पठिष्यते, तस्य बाधः यथा स्यात् तदर्थं प्रकृते नैग्रहणं कृतं वर्तते। अपि च नाम कृत्स्वरः तदा भवेत् खलु यदा अत्र कृत्प्रत्ययः कश्चन भवति इति चेत् अकरणिरित्यादौ आक्रोशे नञ्यनिः इत्यनिः। सम्यक् इति तत्र एतदर्थं नयः नाम सामान्येन अत्र बुद्धौ एवं स्थापयामः, अकरणि इत्यादिषु प्रयोगेषु कृत्स्वरस्य यथा बाधः स्यात् तदर्थं प्रकृते नैग्रहणं कृतं वर्तते इति भावः। समीचीनम्। अग्रे कथयति, किञ्च तिस्र इत्यत्र तिसृभ्यो जसः इति सतिशिष्टोऽपि विभक्तिस्वरः नञ्स्वरेण बाध्यते। यदि तिस्र इति प्रसङ्गेन क्वचित् नयः प्रसङ्गः वर्तते समासे, तदा तस्यापि नञ्स्वरस्य बाधः भवति। अपि च चत्वारः अनड्वाः इत्यत्र सतिशिष्टः अपि आं स्वरः बाध्यते। नैग्रहणेन एतावन्तः विषयाः सिद्ध्यन्ति इति प्रकृतवार्तिके। अव्यये इत्यत्र जिदृक्षि इत्यादिना धातुना समासं निपात्य इनिः क्रियते। एवं खलु अत्र पाठः नष्टः वर्तते, अत एव एतादृशस्थानेषु भ्रान्तिः अध्येतॄणां वर्तते। एतेन किमुक्तम्, अव्ययेत्यत्र इत्युक्तं खलु, तथा नास्ति, अव्यथीत्यत्र इत्यस्ति। मूले अव्यथी इति चर्चा तु नास्ति खलु अस्मिन् सूत्रे, नास्ति। तर्हि अत्र पाठः नष्टः अस्ति, अव्यथी इति तत्र कर्तव्यं। भवतां पुस्तके यदि पाठः सम्यक् अस्ति तर्हि चिन्ता नास्ति। कथयति, जिदृक्षि इत्यादिना धातुना समासं निपात्य इनिः क्रियते, तस्यापि स्वरस्य बाधनार्थं कुग्रहणं चादिषु पाठाभावात्। नाम कुग्रहणम्, एतत् कुग्रहणविषये च चर्चा क्रियमाणा अस्ति। कुग्रहणं कृतं वर्तते चादिषु पाठाभावात्, नाम तत्र पाठः नास्ति इति कृत्वा, नाम आहत्य प्रकृते नैग्रहणस्य प्रयोजनमिदम् अत्र उक्तं वर्तते। उदाहरणं व्याख्यागतः च विशिष्टः विचारः अत्र अस्माभिः दृष्टः।
अत्र अन्येपि विचाराः वर्तन्ते, तान् आदाय अपि च सूत्रस्य मुख्यं सूत्रं यदत्र आरब्धं वर्तते तस्य सूत्रस्य च उदाहरणान्तराणि वयम् अत्र अग्रिमे पाठे द्रक्ष्यामः. अद्यतनपाठः अत्रैव उपसंह्रियते. मुनित्रयं उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते. श्रौत्रार्हन्ती च निरूण्यैर्महर्षिभिर्हरिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्. एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे प्रथम एष पाठः सम्पन्नतां गतः. नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः.